दशमस्कन्धः अथ सप्तचत्वारिंशोऽध्यायः 47th chapter. श्रीशुक उवाच तं वीक्ष्य कृष्णानुचरं व्रजस्त्रियः प्रलम्बबाहुं नवकञ्चलोचनं पीताम्बरं पुष्करमालिनं लसन्मुखारविन्दं मणिमृष्टकुण्डलम् शुचिस्मिताः कोऽयमपीच्यदर्शनः कुतश्च कस्याच्युतवेषभूषणः इति स्म सर्वाः परिविद्रुवुत्सुकाः तमुत्तमश्लोकपदाम्बुजाश्रयम् तं प्रश्रयेणावनतासु सत्कृतम् सव्रीडहासेक्षणसुमृतादिभिः रहस्य पृच्छन् उपविष्टमासने विज्ञाय सन्देशहरं रमापतेः जानीमस्त्वां यदुपतेः पार्षदं समुपागतम् भर्त्रैः प्रेषितः पुत्रोः भवान् प्रियचिकीर्षया अन्यथा गोव्रजे तस्य स्मरणीयं न चक्ष्महे स्नेहानुबन्धो बन्धूना मुनेरपि सुदुस्त्यजः अन्येषु अर्थकृता मैत्रीयावदर्थविडम्बनम् कुम्भिः स्त्रीषुकृता यत्पत् सुमनस्सु इव षट्पदैः निस्वं त्यजन्ति गणिका कल्पं नृपतिं प्रजाः अधीत विद्या आचार्यं ऋत्विजो दत्त दक्षिणम् खगावीतफलं वृक्षं भुक्त्वा च अतिथयो गृहम् दुग्धं मृगाः तथारण्यं जारो भुक्त्वा रथां स्त्रियम् इति गोप्यो हि गोविन्दे गतवाकाय मानसाः कृष्णदूते व्रजं याते उद्धवे त्यक्तलौकिकाः गायन्त्यः प्रियकर्माणि रुदन्त्यश्च गदह्रियः तस्य संस्मृत्य यानि कैशोरबाल्ययोः काचिन्मधुकरं दृष्ट्वा ध्यायन्ति कृष्णसङ्गमम् प्रियः प्रस्थापितं दूतं कल्पयित्वेदमब्रवीत् गोप्य उवाच मधुपकितव बन्धो मा स्पृशाग्रिं सपत्या कुचविलुलितमाला कुङ्कुमश्मश्रुभिर्नः पहतु यदु सदसि विडम्ब्य यस्य दूतः त्वमीदृक् सकृदधर सुधां स्वा मोहिनी पाययित्वा सुमनस इव सद्यः तत्यजेस्मान् परिचरति कथं पादपद्मं तु पद्मा ह्यपिबत हृतचेता उत्तमश्लोकजल्पैः किमिह बहुषडङ्ग्रे गायसि त्वं यदूनाम् अधिपतिमगृहाण अग्रतो नः पुराणं विजय शपित कुचरुजस्ते कल्पयन्तीष्टमिष्टाः दिवि भुवि चरसायां का स्त्रियस्तद्धुरापाः कपटरुचिरः सद्भ्रूविजृम्भस्य या स्युः शरणरज उपास्ते यस्य भूतद्वयं काया अपि च कृपणपक्षे ह्युत्तमश्लोकशब्दः विसृज शिरसि पादं वेत्त्यहं चाटुकारैः अनुनय विदुषस्ते भेद्य दौत्यैर्मुकुन्दात् स्वकृतैः विसृष्टा मध्यमध्यन्यलोकाया यसृजदकृतचेताः किं नु सन्धेयमस्मिन् मृगयुरिव कपीन्द्रं बिभ्यते लुब्धधर्मा प्रियमकृतविरूपा स्त्रीजिदः कामयाना बलिमपि बलिमत्वा वेष्टयद्वांशमुद्यः तदलमसितसख्यैः दुस्त्यजस्तत्कथार्थः यदनुचरितलीला कर्णपीयूषविप्रुट सकृदधनविदूतद्वन्द्वधर्मा विनष्टाः सपदि गृहकुटुम्बं तेन मुत्सृज्य भगव इह विहङ्गा भिक्षुचर्याचरन्ति वयमृतमिव जिह्वा व्याहृतं श्रद्धदानाः कुलिकरुतमिवाज्ञा कृष्णवध्वो हरिण्यः ददृशुरसकृते तन्नखस्पर्शति स्मररुच उपमन्त्रिन् भन्यताम् अन्यवार्ता प्रियसख पुनरागा प्रेयसा प्रेषित किं वरय किमनुरुद्धे माननीयोऽसि मेङ्ग नयसि कथमिहास्मादुस्त्यजद्वन्द्वपार्श्व सततमुरसि सौम्य श्रीर्वधू साकमास्ते
अपिबत मधुपुर्यामार्यपुत्रोऽधुनास्ते स्मरति स पितृगेहान् सौम्यबन्धूंश्च गोपान् क्वचिदपि स कथानः किङ्करीणां गृह्णीते भुजमगुरुसुगन्धं मूर्ध्यदास्यत् कदा नो श्रीशुक उवाच अतोद्धवो निशम्येवं कृष्णदर्शनलालसाः सान्त्वयन् प्रियसन्देशैः गोपीरिदमभाषत उद्धव उवाच हो यूयं स्वपूर्णार्था भवत्यो लोकपूजिताः वासुदेवे भगवती आसामित्यर्पितं मनः दानव्रततपोः वाचस्वाद्यं संयमैः श्रेयोर्गन्धैश्चान्यैः कृष्णे भक्तिर्हि साध्यते भगवत्युत्तम श्लोके भवति अनुत्तमा भक्तिः प्रवर्तिता निष्ट्या मुनीनामपि दुर्लभा निष्ट्या पुत्रान् पतीन्द्रान् सुजनान् भवनानि च हित्वा वृणीत यूयं यदि कृष्णाख्यं पुरुषं परं सर्वात्मभावोऽधिकृतः भवति नाम दोक्षजे विरहेण महाभागा महान् मे अनुग्रहः कृतः श्रूयता प्रियसन्देशः भवतीनां सुखावगः यमादाय आगतो भद्राहं भर्तुरहस्करः श्रीभगवानुवाच भवतीनां वियोगो मे न हि सर्वात्मना क्वचित् यथा भूतानि भूतेषु कं वायुरग्निर्जलं मही तदाहं च मनः प्राणभूतेन्द्रियगुणाश्रयः आत्मन्येवात्मनात्मानं सृजेऽहन्यमनुपालये आत्ममायानुभावेन भूतेन्द्रियगुणात्मना आत्मा ज्ञानमय शुद्धो व्यतिरिक्तो गुणान्वयः सुषुप्ति स्वप्नजागद्भिः माया वृत्तिभिरीयते येन इन्द्रियार्थान् ध्यायेत स्वप्नवदुत्थितः तन्निरुध्यात् इन्द्रियाणि निद्रः प्रत्यपद्यत एतदन्तः समाम्नायो योगः संख्यं मनीषिणां त्यागस्तपोदमः सत्यं समुद्रान्त इवापगाः यत्त्वहं भवतीनां मयि दूरे वर्ते प्रियो दृशा मनसः सन्निकर्षार्थं मद् अनुध्यानकाम्यया यथा दूरचरे प्रेष्ठे मनाविश्य वर्तते स्त्रीणां च न तथा चेतः सन्निकृष्टे क्षिगोचरे मय्यावेश्य मनः कृत्स्नं विमुक्ता शेषवृत्ति तत् अनुस्मरन्त्यो मां नित्यं अचिरात्मामुपैष्यत या मया क्रीडता रात्र्यावनेऽस्मिन् व्रजा स्थिताः अलब्धरासा कल्पकल्याण्यो महापुर्मद्वीर्यचिन्तया श्रीशुक उवाच एवं प्रियतमादिष्टं माकर्ण्यव्रजयोषितः ताऊचुः उद्धवं प्रीताः तत्सन्देशागतस्मृतिः गोप्य ऊचुः दिष्ट्या हितो हतः कंसो यदूनाथानुभूय कृते दिष्ट्यार्थे लब्ध सर्वार्थैः कुशल्यास्तेच्युतोऽधुना कच्चित् गदाग्रजः सौम्य करोति पुरयोषिता प्रीतिं न स्निग्धसौव्रीड आसूदारेक्षणार्चितः कथं रतिविशेषज्ञः वरयोषिता नानुबध्येत तद्वाक्यैः विभ्रमेश्चानुभाजितः अवस्मरति नः साधो गोविन्दः प्रस्तुते क्वचित् गोष्ठी मध्ये पुरस्त्रीणां ग्राम्या स्वैरकथान्तरे ता किं निशास्मरति यासु तदा प्रियमभिः शशाङ्करण्ये रेमे पुनश्चरणनूपुरार्धगोष्ठ्या अस्माभिः ईडितमनोज्ञ कथः कदाचित् अप्येषति कदाशार्घः तप्तया शुचा सञ्जीवयन्नुनो गात्रैः यतेन्द्रो वनमम्बुदैः कस्मात् कृष्टैर्गायाति प्रप्तराजो इगायितः नरेन्द्रकन्या उद्वाह्य प्रीतः सर्वसुहृद्वृतः किमस्माभिः वनोकोभिः कन्याभिर्वा महात्मनः श्रीपतेराप्तकामस्य क्रियेतार्थकृतात्मनः परं सौख्यं विनैराश्यं स्वैर्याप्याह पिङ्गळा तज्जानतीनां न कृष्णे तदाप्याशानुरत्यया कौत्सहेत सन्ध्यक्तुम् उत्तमश्लोकसंविदम् अनिच्छतोऽपि यस्य श्रीः अङ्गानच्यवते क्वचित् सरिच्छैरवनो देशामे संकर्षण सहायेन कृष्णेन आचरिता प्रभो पुनः पुनः स्मारयन्ति नन्दगोपसुतं बत श्रीनिकेतैः तत्पदकैः विस्मर्तुं नैव शक्नुमः गत्या ललितयोदानः कलिकावलोकनैः माद्र्याङ्गिराहृदयः कथं तं विस्मरामहे हे नाथा हे रमानाथ
व्रजनाथार्तिनाशना मग्धमुद्धर गोविन्द गोकुलं वृजिनार्णवा हे नाथ हे व्रजनाथार्तिनाशना मग्धमुद्धर गोविन्द गोकुलं वृजिनार्णवा श्रीशुक उवाच ततस्ता कृष्णसन्देशैः व्यपेत विरहज्वराः उद्धवं पूजयान् चक्रुः ज्ञात्वात्मानमधोक्षतम् उवास कतिचिन्मासान् गोपीनां विदूतः कृष्णलीला कथां गायन् रमयामास गोकुलम् यावन्त्यहानिनन्दस्य व्रजेवासीत् स उद्धवः व्रजोकसां क्षणप्रायान्यासन् कृष्णस्य वार्तया सरिद्वनगरिद्रोणीक्षन् कुसुमितान् द्रुमान् कृष्णं संस्मारयन् रेमिन् हरिदासो व्रजोकसां दृष्ट्वैवमादिगोपीनां कृष्णावेशात्मविक्लवम् उद्धवः परमप्रीतः तानमस्यन्निदं जगौ एता परं तनुभृतोऽपि गोपवद्गो गोविन्द एव निखिलात्मनिरूढभावाः वाञ्छन्ति यद्भवभियो मुनयो वयं च किं ब्रह्मजन्मभिरनन्तकथारसस्य वेमाश्रियो वनचरीव्यभिचारदुष्टाः कृष्णे क्वचैष परमात्मनिरूढभावः नन्दीश्वरोऽनुवचतो विदुषोऽपि साक्षात् श्रेयस्ततोऽत्यगतराजैवोपयुक्तः नायं श्रियोऽङ्ग उनितान्तरते प्रसादः स्वर्योषितां नलिनगन्धरुचां कुतोऽन्याः रासोत्सवेस्य भुजदण्ड गृहीतकण्डलब्धासिषां यौदगात् व्रजवल्लवीना आसामहो चरणरेणुजुषा आसामहो चरणरेणुजुषामहं स्यात् वृन्दावने किमपि गुल्मलतौषधीनां यादुस्त्यजन् सृजनम् आर्यपतं चयित्वा बेजुर्मुकुन्द पदवीं सुतिभिर्विमृग्यात् यावै श्रियार्चितमजादिविराप्तकामैः योगेश्वरैरपि यदात्मनिरासगोष्ठ्या पृष्टस्य तद्भगवतः चरणारविन्दम् यस्तं स्तनेषु विजहुः परिरभ्यतापम् वन्दे पादरेणुमभीक्ष्णशः यासां हरिकतो गीतं पुनाति भुवनत्रयम् वन्दे नन्दव्रजस्त्रीणां पादरेणुमभीक्ष्णशः यासां हरिकथोद्गीतं पुनाति भुवनत्रयम् श्रीशुक उवाच अथ गोपिरनुज्ञाप्य यशोदानन्दमेव च गोपानामन्त्यदाशार्हो यास्यन्नारुरुहे रतम् तं निर्गतं समासाद्य नानौपायनपानयः नन्दालयोऽनुरागेण प्रावोचन्नस्तु लोचनाः मनसो वृत्तयो न स्युः कृष्णपादाम्बुजाश्रयाः वाचोऽपि दायिनीर्नाम्ना कायः तत्प्रह्वणादिषु कर्म विभ्राम्यमानानामिन्द्रित्वादीश्वरेच्छया मङ्गलाचरिते दाने रतिर्न कृष्ण ईश्वरे एवं सबाधितो गोपैः कृष्णभक्त्या नराधिप उद्धवः पुनरागच्छन् मथुरां कृष्णपालितां कृष्णाय प्रणिपत्याय भक्त्युद्रेकं व्रजोकसां वसुदेवाय रामाय राज्ञे च उपायनान्यदात् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे उद्धव प्रतिज्ञाने सप्तचत्वारिंशोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।